नमोऽस्तु ते व्यास विशाल बुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। आदौ सर्वान् प्रणमामि। जयतु भारतं जयतु संस्कृतं। संस्कृतभारत्याः तेलंगाना प्रान्तस्य विद्वत्परिषत्पक्षतः समायोजिते अस्मिन् श्रीमद्भगवद्गीता अभ्यासवर्गे अद्य समापनसमारोहः। अस्मिन् समारोहे अध्यक्षस्थानम् अलङ्कुर्वन्ति तपोवृद्धाः, ज्ञानवृद्धाः, वयोवृद्धाः, वेदान्तम् आञ्जनेयकुमारस्वामी महाभागाः, तथैव संस्कृतभारत्याः तेलङ्गाणाप्रान्तस्य प्राणभूताः अस्मत्सर्वेषां ज्येष्ठसुहृदः श्रीमन्तः लक्ष्मीनाथाचार्यवर्याः, मंचे उपस्थिताः अन्ये बोधकाः, विद्वत्परिषत् कार्यदर्शी ब्रह्मश्री रंगी सत्यनारायण महोदयः, अस्याः व्याख्यानमालायाः संयोजकः श्रीमान् नमुडूरी आनंद महोदयः, प्रतिदिनं गृहे स्थित्वा ये गीताभ्यासम् अकुर्वन् इदानीं ये भगवतः अनेकदेवता सहितस्य सुब्रह्मण्येश्वरस्य देवालय प्रांगणे साक्षात् प्रत्यक्षं पुरतः उपविष्टाः ज्येष्ठाः श्रोतारः, भ्रातरः, भगिन्यः, बान्धवाः, वैष्णवाः, संस्कृत भारती तेलंगाना पक्षतः सर्वेषां हार्दं स्वागतं। सर्वेभ्यः नमस्कारः। यथा गतवर्षे अयं वर्गः आसीत् तथैव अस्मिन् वर्षे अपि अस्य अभ्यासवर्गस्य आयोजनम् अत्यन्तं सुष्ठुतया समापितम् इति इदानीं धैर्येण वक्तुं वयं पारयामहे। एतेषु प्रायः 33 दिवसेषु के पंडिताः कान् अध्यायान् कस्मिन् कस्मिन् दिवसे बोधितवन्तः इत्यादि विवरणं सर्वम् अस्माभिः प्राप्तमेव, तथा च साक्षात् अनुभूतम् अभ्यस्तमपि च। समारोपे अस्मिन् यतो हि गीताभ्यासस्य समारोपः आरम्भवचनानि आगतिकतया मया उक्तव्यानि आसन् इति कृत्वा तदानीम् अहम् उक्तवान्। यतो हि आरम्भवचनानि अहम् उक्तवान् इति कृत्वा समाप्तिवचनानि अपि वक्तुम् एषः अवकाशः। यद्यपि इदानीम् अत्र मध्यरात्रिः अपि अपगता, तथापि
संस्कृतभारत्याः संस्कृतस्य विद्वत्परिषदः भगवद्गीतायाः भवतां सर्वेषां च वात्सल्यकारणेन या निशा सर्वभूतानां तस्यां जागर्ति संयमी इतिवत् यद्यपि अन्ये सर्वे सुप्ताः तथापि जागृतः सन् अहं जागृत्सु भवत्सु मध्ये उपस्थितोऽस्मि। अस्तु, भगवद्गीतायाः आरम्भः अस्माभिः तत्र दृष्टम्। अस्माकं सर्वेषां जीवभूतानां प्राणिमात्राणां मनुष्यमात्राणाम् अग्रणीः प्रतिनिधिः सन् सः कौन्तेयः पार्थः भगवन्तं पृच्छति, यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम्। जीवने मध्यकाले विपन्नायां स्थितौ मया स्वधर्मः क्षात्रधर्मः हिंसाप्रधानो धर्मः यत्र च परिणामाः केवलं बहूनां नाशः क्षयः भवेत् तादृशः स्वधर्मः मया आचरणीयः उत भैक्ष्यचर्यं यः मम मत्कृते विधर्मः सः श्रेष्ठः अहं ज्ञातुं न पारये इति अङ्गीकृत्य तत्र मम एव कार्पण्यदोषेण स्वभावस्य अपहतत्वात् धर्मविषये चेतसि सम्मोहत्वात् उभयोर्मध्ये किं श्रेयः, किं सुनिश्चितं निश्चितं श्रेयः तत् प्रपन्नाय मह्यं हे भगवन् हे सद्गुरो मां शाधि मां ब्रूहि इति अर्जुनेन पृष्टे सति अशोच्यानन्वशोचस्त्वम् इतः आरभ्य भगवता तस्य सर्वेषां प्रश्नानां समाधानं कृत्वा स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। अतः त्वं यद्यपि मोहात् नेच्छसि कर्तुं तथापि अवश्यः सन् अवश्यं करिष्यसि। अतः मोहं त्यक्त्वा उत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् एवं भगवान् आदिष्टवान्। किञ्च अर्जुन प्रश्नस्य तात्पर्यं केवलं तावन्नासीत्। अतः अनेके योगाः तपसां विषये योगानां विषये ज्ञान विषये कर्म विषये द्वन्द्व विषये त्यागस्य विषये बहूनां प्रश्नानां समाधानं भगवान् अकरोत्। विशेष्य दशमे अध्याये विभूतिः बोधयति, एकादशे विश्वरूपं दर्शयति। तेन विस्मयाविष्टचेताः सः अर्जुनः एतावत्पर्यन्तम् अहं भवन्तं मम सखा मम सारथिः एवं मत्वा यन्मया प्रसभमुक्तं सखेति मत्वा प्रसभं यदुक्तं तत्सर्वं क्षमस्व इति प्रार्थितवान्। अन्ते च भगवता सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति कथनानन्तरं भगवान् श्रीकृष्णः योगेश्वरः स्व उपदेशान् समापयति।
अनन्तरम् एते उपदेशाः, एते आवयोः संवादाः अत्यन्तम् उत्तमाः सन्ति, गुह्याः सन्ति, श्रेष्ठाः सन्ति, सर्ववेदशास्त्रसारभूताः सन्ति। अतः अतपस्काय अभक्ताय अशुशुश्रूषवे अभ्यसूयवे न वाच्यम् इति निषिध्य इमं परमं गुह्यं यः मद्भक्तेषु निवेदयति बोधयति सः मयि परां भक्तिं करोति तेन च अवश्यं मां प्राप्नोति इत्यत्र संशयः नास्ति इति अस्य गीतामृतस्य प्रवचनं श्रवणं प्रसारणं अध्ययनं चिन्तनं मननम् एतत् सर्वं भगवत्प्राप्ति साक्षात् साधनभूतम् इति निवेद्य वस्तुतः मम अत्यन्तं प्रियः कः, प्रियकृत्तमः कः इति चेत् सः एव भवति यः एवं प्रकारेण भगवद्गीतामृतं सर्वान् बोधयति। न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि। अतः अध्येष्यते च य इमम् इत्यादि उक्त्वा अन्ते पुनः अर्जुनं वदति यः श्रद्धावान् यः अनसूयः भवन्तं यः अन्यः यः कश्चन मनुष्यः शृणोति सः अवश्यं पुण्यकर्मणां शुभान् लोकान् प्राप्नुयात् सः मुक्तः भविष्यति इति उभयविधा तस्मै गतिं बोधयित्वा अर्जुनस्य प्रश्नेन गीतोपदेशस्य आरम्भः, भगवत् प्रश्नेन गीतोपदेशस्य उपसंहारः। तत्र अर्जुनस्य प्रश्नः अस्माकं सर्वेषां प्रतिनिधित्वेन भगवन्तं प्रति आसीत्। इदानीं भगवतः प्रश्नः अर्जुनं पुरस्कृत्य अस्माकं सर्वेषां प्रति अस्ति। भगवान श्रीकृष्णः सर्वान्तर्यामी सर्वसाक्षी सर्वज्ञः सर्वशक्तिमान् कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः अकारण करुणावरुणालयः सच्चिदानन्दः शुद्ध बुद्ध मुक्त स्वभावः जगत सृष्टि स्थिति लय कर्ता इत्यादि अनंत कल्याण गुण गण विभूषितः सः परमात्मा अस्मान् सर्वान् जीवान् पृच्छति, प्रश्नं करोति। तत्र पार्थ इति संबोधयति। पार्थ इत्यस्य अर्थः वयं सर्वे इति पूर्वमेव अस्माभिः चिन्तितम्। हे पार्थ, हे मनुष्य, हे जीव, किम् एकाग्रेण चेतसा त्वया एतत् कच्चित् श्रुतं, तथा च हे धनंजय किम् अस्य श्रवणेन मननेन अभ्यासेन ते अज्ञान सम्मोहः प्रनष्टः एवं प्रश्नं कृत्वा प्रश्नद्वयं कृत्वा भगवान् उपरतः उपशान्तः अभवत्। अग्रे भगवतः वाक्यं नास्ति, भगवद्वाक्यम् अग्रे नास्ति। एतदेव भगवद् अन्तिमं वाक्यं, कच्चिद् अज्ञान सम्मोहः प्रनष्टस्ते धनंजय। तदानीं पुनः स्वच्छ निर्मल हृदयः, यस्य हृदये कल्मषं नास्ति, किल्बिषं नास्ति, पापं नास्ति, अज्ञानजन्य संदेहादिकं नास्ति, तादृशः सः धनंजयः पार्थः, सः अत्यन्तं विनीतः भगवत् शरणागतः अर्जुनः वदति,
हे अच्युत त्वत्प्रसादात् मम प्रयत्नेन मम बुद्ध्या मम अभ्यासेन इति न वदति, अपि तु त्वत्प्रसादात्। हे अच्युत त्वत्प्रसादात् मम मोहः नष्टः, इदानीम् अहं मोहरहितः। तथा च मोहकारणेन यत् स्वरूप बोधः मम नष्टः आसीत्, सः स्वरूपबोधः पुनर्जातः, नाम स्मृतिर्लब्धा इति स्वस्य श्रवणस्य भगवदुपदेशस्य फलं प्रकाशयति। तस्य परिणामः कः जातः?